प्यारे भक्तों, सोमवार की शाम हम आपको शिव शक्ति भगवान का एक ऐसा दिव्य चमत्कारी मंत्र सुनाने वाले हैं जिस मंत्र का यदि गलती से भी आपने एक बार जाप कर लिया तो आपकी हर मनोकामना उसी समय पूर्ण हो जाएगी। यह मंत्र बेहद शक्तिशाली है। इस मंत्र की शक्ति इतनी प्रबल है कि यदि कोई व्यक्ति अपने जीवन में इस मंत्र का जाप करे तो उसकी हर परेशानी उसी समय दूर हो जाती है। आपको केवल इस मंत्र का आज के दिन 108 बार जाप करना है। 108 बार के जाप से ही यह मंत्र सिद्ध होगा। यदि किसी कारण से ऐसा लगे कि मंत्र को जाप करने में असमर्थ हैं तो सबसे सरल उपाय है इस मंत्र को अपने मोबाइल में लगाकर आज के दिन 108 बार सुने। ऐसा करने से भी आपको वही लाभ मिलेगा जो मंत्र को जाप करने से मिलता है। तो चलिए इस मंत्र की शुरुआत करते हैं। हे शिव शक्ति भगवान आवाहनं नो शृण्वन्तु सर्वाणि विघ्नानि नाशयन्तु। हे शिव शक्ति भगवान आवाहनं नो शृण्वन्तु सर्वाणि विघ्नानि नाशयन्तु। हे शिव शक्ति भगवान आवाहनं नो शृण्वन्तु सर्वाणि विघ्नानि नाशयन्तु। हे शिव शक्ति भगवान आवाहनं नो शृण्वन्तु सर्वाणि विघ्नानि नाशयन्तु। हे शिव शक्ति भगवान आवाहनं नो शृण्वन्तु सर्वाणि विघ्नानि नाशयन्तु। हे शिव शक्ति भगवान आवाहनं नो शृण्वन्तु सर्वाणि विघ्नानि नाशयन्तु। हे शिव शक्ति भगवान आवाहनं नो शृण्वन्तु सर्वाणि विघ्नानि नाशयन्तु। हे शिव शक्ति भगवान आवाहनं नो शृण्वन्तु सर्वाणि विघ्नानि नाशयन्तु। हे शिव शक्ति भगवान आवाहनं नो शृण्वन्तु सर्वाणि विघ्नानि नाशयन्तु। हे शिव शक्ति भगवान आवाहनं नो शृण्वन्तु सर्वाणि विघ्नानि नाशयन्तु। हे शिव शक्ति भगवान आवाहनं नो शृण्वन्तु सर्वाणि विघ्नानि नाशयन्तु। हे शिव शक्ति भगवान आवाहनं नो शृण्वन्तु सर्वाणि विघ्नानि नाशयन्तु। हे शिव शक्ति भगवान आवाहनं नो शृण्वन्तु सर्वाणि विघ्नानि नाशयन्तु। हे शिव शक्ति भगवान आवाहनं नो शृण्वन्तु सर्वाणि विघ्नानि नाशयन्तु। हे शिव शक्ति भगवान आवाहनं नो शृण्वन्तु सर्वाणि विघ्नानि नाशयन्तु। हे शिव शक्ति भगवान आवाहनं नो शृण्वन्तु सर्वाणि विघ्नानि नाशयन्तु। हे शिव शक्ति भगवान आवाहनं नो शृण्वन्तु सर्वाणि विघ्नानि नाशयन्तु। हे शिव शक्ति भगवान आवाहनं नो शृण्वन्तु सर्वाणि विघ्नानि नाशयन्तु।
हे शिव शक्ति भगवान् आवाहनं नो शृण्वन्तु सर्वाणि विघ्नानि नाश्यन्तु। हे शिव शक्ति भगवान् आवाहनं नो शृण्वन्तु सर्वाणि विघ्नानि नाश्यन्तु। हे शिव शक्ति भगवान् आवाहनं नो शृण्वन्तु सर्वाणि विघ्नानि नाश्यन्तु। हे शिव शक्ति भगवान् आवाहनं नो शृण्वन्तु सर्वाणि विघ्नानि नाश्यन्तु। हे शिव शक्ति भगवान् आवाहनं नो शृण्वन्तु सर्वाणि विघ्नानि नाश्यन्तु। हे शिव शक्ति भगवान् आवाहनं नो शृण्वन्तु सर्वाणि विघ्नानि नाश्यन्तु। हे शिव शक्ति भगवान् आवाहनं नो शृण्वन्तु सर्वाणि विघ्नानि नाश्यन्तु। हे शिव शक्ति भगवान् आवाहनं नो शृण्वन्तु सर्वाणि विघ्नानि नाश्यन्तु। हे शिव शक्ति भगवान् आवाहनं नो शृण्वन्तु सर्वाणि विघ्नानि नाश्यन्तु। हे शिव शक्ति भगवान् आवाहनं नो शृण्वन्तु सर्वाणि विघ्नानि नाश्यन्तु। हे शिव शक्ति भगवान् आवाहनं नो शृण्वन्तु सर्वाणि विघ्नानि नाश्यन्तु। हे शिव शक्ति भगवान् आवाहनं नो शृण्वन्तु सर्वाणि विघ्नानि नाश्यन्तु। हे शिव शक्ति भगवान् आवाहनं नो शृण्वन्तु सर्वाणि विघ्नानि नाश्यन्तु। हे शिव शक्ति भगवान् आवाहनं नो शृण्वन्तु सर्वाणि विघ्नानि नाश्यन्तु। हे शिव शक्ति भगवान् आवाहनं नो शृण्वन्तु सर्वाणि विघ्नानि नाश्यन्तु। हे शिव शक्ति भगवान् आवाहनं नो शृण्वन्तु सर्वाणि विघ्नानि नाश्यन्तु। हे शिव शक्ति भगवान् आवाहनं नो शृण्वन्तु सर्वाणि विघ्नानि नाश्यन्तु। हे शिव शक्ति भगवान् आवाहनं नो शृण्वन्तु सर्वाणि विघ्नानि नाश्यन्तु। हे शिव शक्ति भगवान् आवाहनं नो शृण्वन्तु सर्वाणि विघ्नानि नाश्यन्तु। हे शिव शक्ति भगवान् आवाहनं नो शृण्वन्तु सर्वाणि विघ्नानि नाश्यन्तु। हे शिव शक्ति भगवान् आवाहनं नो शृण्वन्तु सर्वाणि विघ्नानि नाश्यन्तु। हे शिव शक्ति भगवान् आवाहनं नो शृण्वन्तु सर्वाणि विघ्नानि नाश्यन्तु।
हे शिवशक्ति भगवान् आवाहनं नो शृण्वन्तु सर्वाणि विघ्नानि नाश्यन्तु। हे शिवशक्ति भगवान् आवाहनं नो शृण्वन्तु सर्वाणि विघ्नानि नाश्यन्तु। हे शिवशक्ति भगवान् आवाहनं नो शृण्वन्तु सर्वाणि विघ्नानि नाश्यन्तु। हे शिवशक्ति भगवान् आवाहनं नो शृण्वन्तु सर्वाणि विघ्नानि नाश्यन्तु। हे शिवशक्ति भगवान् आवाहनं नो शृण्वन्तु सर्वाणि विघ्नानि नाश्यन्तु। हे शिवशक्ति भगवान् आवाहनं नो शृण्वन्तु सर्वाणि विघ्नानि नाश्यन्तु। हे शिवशक्ति भगवान् आवाहनं नो शृण्वन्तु सर्वाणि विघ्नानि नाश्यन्तु। हे शिवशक्ति भगवान् आवाहनं नो शृण्वन्तु सर्वाणि विघ्नानि नाश्यन्तु। हे शिवशक्ति भगवान् आवाहनं नो शृण्वन्तु सर्वाणि विघ्नानि नाश्यन्तु। हे शिवशक्ति भगवान् आवाहनं नो शृण्वन्तु सर्वाणि विघ्नानि नाश्यन्तु। हे शिवशक्ति भगवान् आवाहनं नो शृण्वन्तु सर्वाणि विघ्नानि नाश्यन्तु। हे शिवशक्ति भगवान् आवाहनं नो शृण्वन्तु सर्वाणि विघ्नानि नाश्यन्तु। हे शिवशक्ति भगवान् आवाहनं नो शृण्वन्तु सर्वाणि विघ्नानि नाश्यन्तु। हे शिवशक्ति भगवान् आवाहनं नो शृण्वन्तु सर्वाणि विघ्नानि नाश्यन्तु। हे शिवशक्ति भगवान् आवाहनं नो शृण्वन्तु सर्वाणि विघ्नानि नाश्यन्तु। हे शिवशक्ति भगवान् आवाहनं नो शृण्वन्तु सर्वाणि विघ्नानि नाश्यन्तु। हे शिवशक्ति भगवान् आवाहनं नो शृण्वन्तु सर्वाणि विघ्नानि नाश्यन्तु। हे शिवशक्ति भगवान् आवाहनं नो शृण्वन्तु सर्वाणि विघ्नानि नाश्यन्तु। हे शिवशक्ति भगवान् आवाहनं नो शृण्वन्तु सर्वाणि विघ्नानि नाश्यन्तु। हे शिवशक्ति भगवान् आवाहनं नो शृण्वन्तु सर्वाणि विघ्नानि नाश्यन्तु। हे शिवशक्ति भगवान् आवाहनं नो शृण्वन्तु सर्वाणि विघ्नानि नाश्यन्तु। हे शिवशक्ति भगवान् आवाहनं नो शृण्वन्तु सर्वाणि विघ्नानि नाश्यन्तु।
हे शिवशक्ति भगवान् आवाहनं नो शृण्वन्तु सर्वाणि विघ्नानि नाशयन्तु। हे शिवशक्ति भगवान् आवाहनं नो शृण्वन्तु सर्वाणि विघ्नानि नाशयन्तु। हे शिवशक्ति भगवान् आवाहनं नो शृण्वन्तु सर्वाणि विघ्नानि नाशयन्तु। हे शिवशक्ति भगवान् आवाहनं नो शृण्वन्तु सर्वाणि विघ्नानि नाशयन्तु। हे शिवशक्ति भगवान् आवाहनं नो शृण्वन्तु सर्वाणि विघ्नानि नाशयन्तु। हे शिवशक्ति भगवान् आवाहनं नो शृण्वन्तु सर्वाणि विघ्नानि नाशयन्तु। हे शिवशक्ति भगवान् आवाहनं नो शृण्वन्तु सर्वाणि विघ्नानि नाशयन्तु। हे शिवशक्ति भगवान् आवाहनं नो शृण्वन्तु सर्वाणि विघ्नानि नाशयन्तु। हे शिवशक्ति भगवान् आवाहनं नो शृण्वन्तु सर्वाणि विघ्नानि नाशयन्तु। हे शिवशक्ति भगवान् आवाहनं नो शृण्वन्तु सर्वाणि विघ्नानि नाशयन्तु। हे शिवशक्ति भगवान् आवाहनं नो शृण्वन्तु सर्वाणि विघ्नानि नाशयन्तु। हे शिवशक्ति भगवान् आवाहनं नो शृण्वन्तु सर्वाणि विघ्नानि नाशयन्तु। हे शिवशक्ति भगवान् आवाहनं नो शृण्वन्तु सर्वाणि विघ्नानि नाशयन्तु। हे शिवशक्ति भगवान् आवाहनं नो शृण्वन्तु सर्वाणि विघ्नानि नाशयन्तु। हे शिवशक्ति भगवान् आवाहनं नो शृण्वन्तु सर्वाणि विघ्नानि नाशयन्तु। हे शिवशक्ति भगवान् आवाहनं नो शृण्वन्तु सर्वाणि विघ्नानि नाशयन्तु। हे शिवशक्ति भगवान् आवाहनं नो शृण्वन्तु सर्वाणि विघ्नानि नाशयन्तु। हे शिवशक्ति भगवान् आवाहनं नो शृण्वन्तु सर्वाणि विघ्नानि नाशयन्तु। हे शिवशक्ति भगवान् आवाहनं नो शृण्वन्तु सर्वाणि विघ्नानि नाशयन्तु। हे शिवशक्ति भगवान् आवाहनं नो शृण्वन्तु सर्वाणि विघ्नानि नाशयन्तु। हे शिवशक्ति भगवान् आवाहनं नो शृण्वन्तु सर्वाणि विघ्नानि नाशयन्तु। हे शिवशक्ति भगवान् आवाहनं नो शृण्वन्तु सर्वाणि विघ्नानि नाशयन्तु।
हे शिवशक्ति भगवान् आवाहनं नो शृण्वन्तु सर्वाणि विघ्नानि नाश्यन्तु। हे शिवशक्ति भगवान् आवाहनं नो शृण्वन्तु सर्वाणि विघ्नानि नाश्यन्तु। हे शिवशक्ति भगवान् आवाहनं नो शृण्वन्तु सर्वाणि विघ्नानि नाश्यन्तु। हे शिवशक्ति भगवान् आवाहनं नो शृण्वन्तु सर्वाणि विघ्नानि नाश्यन्तु। हे शिवशक्ति भगवान् आवाहनं नो शृण्वन्तु सर्वाणि विघ्नानि नाश्यन्तु। हे शिवशक्ति भगवान् आवाहनं नो शृण्वन्तु सर्वाणि विघ्नानि नाश्यन्तु। हे शिवशक्ति भगवान् आवाहनं नो शृण्वन्तु सर्वाणि विघ्नानि नाश्यन्तु। हे शिवशक्ति भगवान् आवाहनं नो शृण्वन्तु सर्वाणि विघ्नानि नाश्यन्तु। हे शिवशक्ति भगवान् आवाहनं नो शृण्वन्तु सर्वाणि विघ्नानि नाश्यन्तु। हे शिवशक्ति भगवान् आवाहनं नो शृण्वन्तु सर्वाणि विघ्नानि नाश्यन्तु। हे शिवशक्ति भगवान् आवाहनं नो शृण्वन्तु सर्वाणि विघ्नानि नाश्यन्तु। हे शिवशक्ति भगवान् आवाहनं नो शृण्वन्तु सर्वाणि विघ्नानि नाश्यन्तु। हे शिवशक्ति भगवान् आवाहनं नो शृण्वन्तु सर्वाणि विघ्नानि नाश्यन्तु। हे शिवशक्ति भगवान् आवाहनं नो शृण्वन्तु सर्वाणि विघ्नानि नाश्यन्तु। हे शिवशक्ति भगवान् आवाहनं नो शृण्वन्तु सर्वाणि विघ्नानि नाश्यन्तु। हे शिवशक्ति भगवान् आवाहनं नो शृण्वन्तु सर्वाणि विघ्नानि नाश्यन्तु। हे शिवशक्ति भगवान् आवाहनं नो शृण्वन्तु सर्वाणि विघ्नानि नाश्यन्तु। हे शिवशक्ति भगवान् आवाहनं नो शृण्वन्तु सर्वाणि विघ्नानि नाश्यन्तु। हे शिवशक्ति भगवान् आवाहनं नो शृण्वन्तु सर्वाणि विघ्नानि नाश्यन्तु। हे शिवशक्ति भगवान् आवाहनं नो शृण्वन्तु सर्वाणि विघ्नानि नाश्यन्तु। हे शिवशक्ति भगवान् आवाहनं नो शृण्वन्तु सर्वाणि विघ्नानि नाश्यन्तु। हे शिवशक्ति भगवान् आवाहनं नो शृण्वन्तु सर्वाणि विघ्नानि नाश्यन्तु। हे
शिवशक्ति भगवान् आवाहनं नो शृण्वन्तु सर्वाणि विघ्नानि नाशयन्तु। हे शिवशक्ति भगवान् आवाहनं नो शृण्वन्तु सर्वाणि विघ्नानि नाशयन्तु। हे शिवशक्ति भगवान् आवाहनं नो शृण्वन्तु सर्वाणि विघ्नानि नाशयन्तु। हे शिवशक्ति भगवान् आवाहनं नो शृण्वन्तु सर्वाणि विघ्नानि नाशयन्तु। हे शिवशक्ति भगवान् आवाहनं नो शृण्वन्तु सर्वाणि विघ्नानि नाशयन्तु। हे शिवशक्ति भगवान् आवाहनं नो शृण्वन्तु सर्वाणि विघ्नानि नाशयन्तु। हे शिवशक्ति भगवान् आवाहनं नो शृण्वन्तु सर्वाणि विघ्नानि नाशयन्तु। हे शिवशक्ति भगवान् आवाहनं नो शृण्वन्तु सर्वाणि विघ्नानि नाशयन्तु। हे शिवशक्ति भगवान् आवाहनं नो शृण्वन्तु सर्वाणि विघ्नानि नाशयन्तु। हे शिवशक्ति भगवान् आवाहनं नो शृण्वन्तु सर्वाणि विघ्नानि नाशयन्तु। हे शिवशक्ति भगवान् आवाहनं नो शृण्वन्तु सर्वाणि विघ्नानि नाशयन्तु। हे शिवशक्ति भगवान् आवाहनं नो शृण्वन्तु सर्वाणि विघ्नानि नाशयन्तु। हे शिवशक्ति भगवान् आवाहनं नो शृण्वन्तु सर्वाणि विघ्नानि नाशयन्तु। हे शिवशक्ति भगवान् आवाहनं नो शृण्वन्तु सर्वाणि विघ्नानि नाशयन्तु। हे शिवशक्ति भगवान् आवाहनं नो शृण्वन्तु सर्वाणि विघ्नानि नाशयन्तु। हे शिवशक्ति भगवान् आवाहनं नो शृण्वन्तु सर्वाणि विघ्नानि नाशयन्तु। हे शिवशक्ति भगवान् आवाहनं नो शृण्वन्तु सर्वाणि विघ्नानि नाशयन्तु। हे शिवशक्ति भगवान् आवाहनं नो शृण्वन्तु सर्वाणि विघ्नानि नाशयन्तु। हे शिवशक्ति भगवान् आवाहनं नो शृण्वन्तु सर्वाणि विघ्नानि नाशयन्तु। हे शिवशक्ति भगवान् आवाहनं नो शृण्वन्तु सर्वाणि विघ्नानि नाशयन्तु। हे शिवशक्ति भगवान् आवाहनं नो शृण्वन्तु सर्वाणि विघ्नानि नाशयन्तु। हे शिवशक्ति भगवान् आवाहनं नो शृण्वन्तु सर्वाणि विघ्नानि नाशयन्तु।
हे शिवशक्ति भगवान् आवाहनं नो शृण्वन्तु सर्वाणि विघ्नानि नाश्यन्तु। हे शिवशक्ति भगवान् आवाहनं नो शृण्वन्तु सर्वाणि विघ्नानि नाश्यन्तु। हे शिवशक्ति भगवान् आवाहनं नो शृण्वन्तु सर्वाणि विघ्नानि नाश्यन्तु। हे शिवशक्ति भगवान् आवाहनं नो शृण्वन्तु सर्वाणि विघ्नानि नाश्यन्तु। हे शिवशक्ति भगवान् आवाहनं नो शृण्वन्तु सर्वाणि विघ्नानि नाश्यन्तु। हे शिवशक्ति भगवान् आवाहनं नो शृण्वन्तु सर्वाणि विघ्नानि नाश्यन्तु। हे शिवशक्ति भगवान् आवाहनं नो शृण्वन्तु सर्वाणि विघ्नानि नाश्यन्तु। हे शिवशक्ति भगवान् आवाहनं नो शृण्वन्तु सर्वाणि विघ्नानि नाश्यन्तु। हे शिवशक्ति भगवान् आवाहनं नो शृण्वन्तु सर्वाणि विघ्नानि नाश्यन्तु। हे शिवशक्ति भगवान् आवाहनं नो शृण्वन्तु सर्वाणि विघ्नानि नाश्यन्तु। हे शिवशक्ति भगवान् आवाहनं नो शृण्वन्तु सर्वाणि विघ्नानि नाश्यन्तु। हे शिवशक्ति भगवान् आवाहनं नो शृण्वन्तु सर्वाणि विघ्नानि नाश्यन्तु। हे शिवशक्ति भगवान् आवाहनं नो शृण्वन्तु सर्वाणि विघ्नानि नाश्यन्तु। हे शिवशक्ति भगवान् आवाहनं नो शृण्वन्तु सर्वाणि विघ्नानि नाश्यन्तु। हे शिवशक्ति भगवान् आवाहनं नो शृण्वन्तु सर्वाणि विघ्नानि नाश्यन्तु। हे शिवशक्ति भगवान् आवाहनं नो शृण्वन्तु सर्वाणि विघ्नानि नाश्यन्तु। हे शिवशक्ति भगवान् आवाहनं नो शृण्वन्तु सर्वाणि विघ्नानि नाश्यन्तु। हे शिवशक्ति भगवान् आवाहनं नो शृण्वन्तु सर्वाणि विघ्नानि नाश्यन्तु। हे शिवशक्ति भगवान् आवाहनं नो शृण्वन्तु सर्वाणि विघ्नानि नाश्यन्तु। हे शिवशक्ति भगवान् आवाहनं नो शृण्वन्तु सर्वाणि विघ्नानि नाश्यन्तु। हे शिवशक्ति भगवान् आवाहनं नो शृण्वन्तु सर्वाणि विघ्नानि नाश्यन्तु। हे शिवशक्ति भगवान् आवाहनं नो शृण्वन्तु सर्वाणि विघ्नानि नाश्यन्तु।
हे शिवशक्ति भगवान् आवाहनं नो शृण्वन्तु सर्वाणि विघ्नानि नाशयन्तु। हे शिवशक्ति भगवान् आवाहनं नो शृण्वन्तु सर्वाणि विघ्नानि नाशयन्तु। हे शिवशक्ति भगवान् आवाहनं नो शृण्वन्तु सर्वाणि विघ्नानि नाशयन्तु। हे शिवशक्ति भगवान् आवाहनं नो शृण्वन्तु सर्वाणि विघ्नानि नाशयन्तु। हे शिवशक्ति भगवान् आवाहनं नो शृण्वन्तु सर्वाणि विघ्नानि नाशयन्तु। हे शिवशक्ति भगवान् आवाहनं नो शृण्वन्तु सर्वाणि विघ्नानि नाशयन्तु। हे शिवशक्ति भगवान् आवाहनं नो शृण्वन्तु सर्वाणि विघ्नानि नाशयन्तु। हे शिवशक्ति भगवान् आवाहनं नो शृण्वन्तु सर्वाणि विघ्नानि नाशयन्तु। हे शिवशक्ति भगवान् आवाहनं नो शृण्वन्तु सर्वाणि विघ्नानि नाशयन्तु। हे शिवशक्ति भगवान् आवाहनं नो शृण्वन्तु सर्वाणि विघ्नानि नाशयन्तु। हे शिवशक्ति भगवान् आवाहनं नो शृण्वन्तु सर्वाणि विघ्नानि नाशयन्तु। हे शिवशक्ति भगवान् आवाहनं नो शृण्वन्तु सर्वाणि विघ्नानि नाशयन्तु। हे शिवशक्ति भगवान् आवाहनं नो शृण्वन्तु सर्वाणि विघ्नानि नाशयन्तु। हे शिवशक्ति भगवान् आवाहनं नो शृण्वन्तु सर्वाणि विघ्नानि नाशयन्तु। हे शिवशक्ति भगवान् आवाहनं नो शृण्वन्तु सर्वाणि विघ्नानि नाशयन्तु। हे शिवशक्ति भगवान् आवाहनं नो शृण्वन्तु सर्वाणि विघ्नानि नाशयन्तु। हे शिवशक्ति भगवान् आवाहनं नो शृण्वन्तु सर्वाणि विघ्नानि नाशयन्तु। हे शिवशक्ति भगवान् आवाहनं नो शृण्वन्तु सर्वाणि विघ्नानि नाशयन्तु। हे शिवशक्ति भगवान् आवाहनं नो शृण्वन्तु सर्वाणि विघ्नानि नाशयन्तु। हे शिवशक्ति भगवान् आवाहनं नो शृण्वन्तु सर्वाणि विघ्नानि नाशयन्तु। हे शिवशक्ति भगवान् आवाहनं नो शृण्वन्तु सर्वाणि विघ्नानि नाशयन्तु। हे शिवशक्ति भगवान् आवाहनं नो शृण्वन्तु सर्वाणि विघ्नानि नाशयन्तु।
हे शिवशक्ति भगवान् आवाहनं नो शृण्वन्तु सर्वाणि विघ्नानि नाश्यन्तु। हे शिवशक्ति भगवान् आवाहनं नो शृण्वन्तु सर्वाणि विघ्नानि नाश्यन्तु। हे शिवशक्ति भगवान् आवाहनं नो शृण्वन्तु सर्वाणि विघ्नानि नाश्यन्तु। हे शिवशक्ति भगवान् आवाहनं नो शृण्वन्तु सर्वाणि विघ्नानि नाश्यन्तु। हे शिवशक्ति भगवान् आवाहनं नो शृण्वन्तु सर्वाणि विघ्नानि नाश्यन्तु। हे शिवशक्ति भगवान् आवाहनं नो शृण्वन्तु सर्वाणि विघ्नानि नाश्यन्तु। हे शिवशक्ति भगवान् आवाहनं नो शृण्वन्तु सर्वाणि विघ्नानि नाश्यन्तु। हे शिवशक्ति भगवान् आवाहनं नो शृण्वन्तु सर्वाणि विघ्नानि नाश्यन्तु। हे शिवशक्ति भगवान् आवाहनं नो शृण्वन्तु सर्वाणि विघ्नानि नाश्यन्तु। हे शिवशक्ति भगवान् आवाहनं नो शृण्वन्तु सर्वाणि विघ्नानि नाश्यन्तु। हे शिवशक्ति भगवान् आवाहनं नो शृण्वन्तु सर्वाणि विघ्नानि नाश्यन्तु। हे शिवशक्ति भगवान् आवाहनं नो शृण्वन्तु सर्वाणि विघ्नानि नाश्यन्तु। हे शिवशक्ति भगवान् आवाहनं नो शृण्वन्तु सर्वाणि विघ्नानि नाश्यन्तु। हे शिवशक्ति भगवान् आवाहनं नो शृण्वन्तु सर्वाणि विघ्नानि नाश्यन्तु। हे शिवशक्ति भगवान् आवाहनं नो शृण्वन्तु सर्वाणि विघ्नानि नाश्यन्तु। हे शिवशक्ति भगवान् आवाहनं नो शृण्वन्तु सर्वाणि विघ्नानि नाश्यन्तु। हे शिवशक्ति भगवान् आवाहनं नो शृण्वन्तु सर्वाणि विघ्नानि नाश्यन्तु। हे शिवशक्ति भगवान् आवाहनं नो शृण्वन्तु सर्वाणि विघ्नानि नाश्यन्तु। हे शिवशक्ति भगवान् आवाहनं नो शृण्वन्तु सर्वाणि विघ्नानि नाश्यन्तु। हे शिवशक्ति भगवान् आवाहनं नो शृण्वन्तु सर्वाणि विघ्नानि नाश्यन्तु। हे शिवशक्ति भगवान् आवाहनं नो शृण्वन्तु सर्वाणि विघ्नानि नाश्यन्तु। हे शिवशक्ति भगवान् आवाहनं नो शृण्वन्तु सर्वाणि विघ्नानि नाश्यन्तु।
हे शिवशक्ति भगवान् आवाहनं नो शृण्वन्तु सर्वाणि विघ्नानि नाशयन्तु। हे शिवशक्ति भगवान् आवाहनं नो शृण्वन्तु सर्वाणि विघ्नानि नाशयन्तु। हे शिवशक्ति भगवान् आवाहनं नो शृण्वन्तु सर्वाणि विघ्नानि नाशयन्तु। हे शिवशक्ति भगवान् आवाहनं नो शृण्वन्तु सर्वाणि विघ्नानि नाशयन्तु। हे शिवशक्ति भगवान् आवाहनं नो शृण्वन्तु सर्वाणि विघ्नानि नाशयन्तु। हे शिवशक्ति भगवान् आवाहनं नो शृण्वन्तु सर्वाणि विघ्नानि नाशयन्तु। हे शिवशक्ति भगवान् आवाहनं नो शृण्वन्तु सर्वाणि विघ्नानि नाशयन्तु। हे शिवशक्ति भगवान् आवाहनं नो शृण्वन्तु सर्वाणि विघ्नानि नाशयन्तु। हे शिवशक्ति भगवान् आवाहनं नो शृण्वन्तु सर्वाणि विघ्नानि नाशयन्तु। हे शिवशक्ति भगवान् आवाहनं नो शृण्वन्तु सर्वाणि विघ्नानि नाशयन्तु। हे शिवशक्ति भगवान् आवाहनं नो शृण्वन्तु सर्वाणि विघ्नानि नाशयन्तु। हे शिवशक्ति भगवान् आवाहनं नो शृण्वन्तु सर्वाणि विघ्नानि नाशयन्तु। हे शिवशक्ति भगवान् आवाहनं नो शृण्वन्तु सर्वाणि विघ्नानि नाशयन्तु। हे शिवशक्ति भगवान् आवाहनं नो शृण्वन्तु सर्वाणि विघ्नानि नाशयन्तु। हे शिवशक्ति भगवान् आवाहनं नो शृण्वन्तु सर्वाणि विघ्नानि नाशयन्तु। हे शिवशक्ति भगवान् आवाहनं नो शृण्वन्तु सर्वाणि विघ्नानि नाशयन्तु। हे शिवशक्ति भगवान् आवाहनं नो शृण्वन्तु सर्वाणि विघ्नानि नाशयन्तु। हे शिवशक्ति भगवान् आवाहनं नो शृण्वन्तु सर्वाणि विघ्नानि नाशयन्तु। हे शिवशक्ति भगवान् आवाहनं नो शृण्वन्तु सर्वाणि विघ्नानि नाशयन्तु। हे शिवशक्ति भगवान् आवाहनं नो शृण्वन्तु सर्वाणि विघ्नानि नाशयन्तु। हे शिवशक्ति भगवान् आवाहनं नो शृण्वन्तु सर्वाणि विघ्नानि नाशयन्तु। हे शिवशक्ति भगवान् आवाहनं नो शृण्वन्तु सर्वाणि विघ्नानि नाशयन्तु।
हे शिवशक्ति भगवान् आवाहनं नो शृण्वन्तु सर्वाणि विघ्नानि नाश्यन्तु। हे शिवशक्ति भगवान् आवाहनं नो शृण्वन्तु सर्वाणि विघ्नानि नाश्यन्तु। हे शिवशक्ति भगवान् आवाहनं नो शृण्वन्तु सर्वाणि विघ्नानि नाश्यन्तु। हे शिवशक्ति भगवान् आवाहनं नो शृण्वन्तु सर्वाणि विघ्नानि नाश्यन्तु। हे शिवशक्ति भगवान् आवाहनं नो शृण्वन्तु सर्वाणि विघ्नानि नाश्यन्तु। हे शिवशक्ति भगवान् आवाहनं नो शृण्वन्तु सर्वाणि विघ्नानि नाश्यन्तु। हे शिवशक्ति भगवान् आवाहनं नो शृण्वन्तु सर्वाणि विघ्नानि नाश्यन्तु। हे शिवशक्ति भगवान् आवाहनं नो शृण्वन्तु सर्वाणि विघ्नानि नाश्यन्तु। हे शिवशक्ति भगवान् आवाहनं नो शृण्वन्तु सर्वाणि विघ्नानि नाश्यन्तु। हे शिवशक्ति भगवान् आवाहनं नो शृण्वन्तु सर्वाणि विघ्नानि नाश्यन्तु। हे शिवशक्ति भगवान् आवाहनं नो शृण्वन्तु सर्वाणि विघ्नानि नाश्यन्तु। हे शिवशक्ति भगवान् आवाहनं नो शृण्वन्तु सर्वाणि विघ्नानि नाश्यन्तु। हे शिवशक्ति भगवान् आवाहनं नो शृण्वन्तु सर्वाणि विघ्नानि नाश्यन्तु। हे शिवशक्ति भगवान् आवाहनं नो शृण्वन्तु सर्वाणि विघ्नानि नाश्यन्तु। हे शिवशक्ति भगवान् आवाहनं नो शृण्वन्तु सर्वाणि विघ्नानि नाश्यन्तु। हे शिवशक्ति भगवान् आवाहनं नो शृण्वन्तु सर्वाणि विघ्नानि नाश्यन्तु। हे शिवशक्ति भगवान् आवाहनं नो शृण्वन्तु सर्वाणि विघ्नानि नाश्यन्तु। हे शिवशक्ति भगवान् आवाहनं नो शृण्वन्तु सर्वाणि विघ्नानि नाश्यन्तु। हे शिवशक्ति भगवान् आवाहनं नो शृण्वन्तु सर्वाणि विघ्नानि नाश्यन्तु। हे शिवशक्ति भगवान् आवाहनं नो शृण्वन्तु सर्वाणि विघ्नानि नाश्यन्तु। हे शिवशक्ति भगवान् आवाहनं नो शृण्वन्तु सर्वाणि विघ्नानि नाश्यन्तु। हे शिवशक्ति भगवान् आवाहनं नो शृण्वन्तु सर्वाणि विघ्नानि नाश्यन्तु।
हे शिवशक्ति भगवान् आवाहनं नो शृण्वन्तु सर्वाणि विघ्नानि नाशयन्तु। हे शिवशक्ति भगवान् आवाहनं नो शृण्वन्तु सर्वाणि विघ्नानि नाशयन्तु। हे शिवशक्ति भगवान् आवाहनं नो शृण्वन्तु सर्वाणि विघ्नानि नाशयन्तु। हे शिवशक्ति भगवान् आवाहनं नो शृण्वन्तु सर्वाणि विघ्नानि नाशयन्तु। हे शिवशक्ति भगवान् आवाहनं नो शृण्वन्तु सर्वाणि विघ्नानि नाशयन्तु। हे शिवशक्ति भगवान् आवाहनं नो शृण्वन्तु सर्वाणि विघ्नानि नाशयन्तु। हे शिवशक्ति भगवान् आवाहनं नो शृण्वन्तु सर्वाणि विघ्नानि नाशयन्तु। हे शिवशक्ति भगवान् आवाहनं नो शृण्वन्तु सर्वाणि विघ्नानि नाशयन्तु। हे शिवशक्ति भगवान् आवाहनं नो शृण्वन्तु सर्वाणि विघ्नानि नाशयन्तु। हे शिवशक्ति भगवान् आवाहनं नो शृण्वन्तु सर्वाणि विघ्नानि नाशयन्तु। हे शिवशक्ति भगवान् आवाहनं नो शृण्वन्तु सर्वाणि विघ्नानि नाशयन्तु। हे शिवशक्ति भगवान् आवाहनं नो शृण्वन्तु सर्वाणि विघ्नानि नाशयन्तु। हे शिवशक्ति भगवान् आवाहनं नो शृण्वन्तु सर्वाणि विघ्नानि नाशयन्तु। हे शिवशक्ति भगवान् आवाहनं नो शृण्वन्तु सर्वाणि विघ्नानि नाशयन्तु। हे शिवशक्ति भगवान् आवाहनं नो शृण्वन्तु सर्वाणि विघ्नानि नाशयन्तु। हे शिवशक्ति भगवान् आवाहनं नो शृण्वन्तु सर्वाणि विघ्नानि नाशयन्तु। हे शिवशक्ति भगवान् आवाहनं नो शृण्वन्तु सर्वाणि विघ्नानि नाशयन्तु। हे शिवशक्ति भगवान् आवाहनं नो शृण्वन्तु सर्वाणि विघ्नानि नाशयन्तु। हे शिवशक्ति भगवान् आवाहनं नो शृण्वन्तु सर्वाणि विघ्नानि नाशयन्तु। हे शिवशक्ति भगवान् आवाहनं नो शृण्वन्तु सर्वाणि विघ्नानि नाशयन्तु। हे शिवशक्ति भगवान् आवाहनं नो शृण्वन्तु सर्वाणि विघ्नानि नाशयन्तु। हे शिवशक्ति भगवान् आवाहनं नो शृण्वन्तु सर्वाणि विघ्नानि नाशयन्तु।
हे शिवशक्ति भगवान् आवाहनं नो शृण्वन्तु सर्वाणि विघ्नानि नाशयन्तु। हे शिवशक्ति भगवान् आवाहनं नो शृण्वन्तु सर्वाणि विघ्नानि नाशयन्तु। हे शिवशक्ति भगवान् आवाहनं नो शृण्वन्तु सर्वाणि विघ्नानि नाशयन्तु। हे शिवशक्ति भगवान् आवाहनं नो शृण्वन्तु सर्वाणि विघ्नानि नाशयन्तु। हे शिवशक्ति भगवान् आवाहनं नो शृण्वन्तु सर्वाणि विघ्नानि नाशयन्तु। हे शिवशक्ति भगवान् आवाहनं नो शृण्वन्तु सर्वाणि विघ्नानि नाशयन्तु। हे शिवशक्ति भगवान् आवाहनं नो शृण्वन्तु सर्वाणि विघ्नानि नाशयन्तु। हे शिवशक्ति भगवान् आवाहनं नो शृण्वन्तु सर्वाणि विघ्नानि नाशयन्तु। हे शिवशक्ति भगवान् आवाहनं नो शृण्वन्तु सर्वाणि विघ्नानि नाशयन्तु। हे शिवशक्ति भगवान् आवाहनं नो शृण्वन्तु सर्वाणि विघ्नानि नाशयन्तु।